आतून इन्द्रक्षमन्तं चित्रं ग्राभं सङ्ग्रभाय महाहस्ते दक्षिणेन विद्माहित्वा तुविकोर्मिन्तु विदेष्णन्तु विमघम् तुविमात्रमवभिः न हित्वा शूरदेवानुमत्ता सोदित्सन्तम् भीमन्नगां वारयन्ते एतोऽन्विन्द्रं स्तवामेषानं वस्वस्वराजम् न राधसामर्ध्युषन्नः प्रस्तोषदुपगासि शत्स्रवत्सामगीयमानम् अभिराधसा जुगुरुता आनो भरदक्षिणेनाभिसव्येन प्रमृषा इन्द्रमानो वसोन्निर्भाक उपक्रमस्वाभरदृशता धृष्णो जनानाम् अदाशूष्टरस्य वेदाः इन्द्रय उनुते अस्ति वाजो विप्रेभिः सनित्वः अस्माभिः सुतं सनुहे सद्यो जुवस्ते वाजा अस्मभ्यं विश्वश्चन्द्राः वशैश्च वक्षो जरन्ते हरिः ओम्।